ओं श्री महागणाधिपतये नमः। श्री महासरस्वत्यै नमः। श्री गुरुभ्यो नमः। हरि ओं। अथ श्री बटुकभैरवस्तवराजः अष्टोत्तरशतनामस्तोत्रसहितम्। ओं कैलासशिखरासीनं देवदेवं जगद्गुरुं शङ्करं परिपप्रच्छ पार्वती परमेश्वरं। श्रीपार्वत्युवाच भगवन् सर्वधर्मज्ञ सर्वशास्त्रागमादिषु आपतुद्धारणं मन्त्रं सर्वसिद्धिप्रदं नृणां सर्वेषां चैव भूतानां हितार्थं वाञ्छितं मया विशेषतस्तु राज्ञां वै शान्तिपुष्टिप्रसाधनम् अङ्गन्यासकरन्यास बीजन्याससमन्वितं वक्तुमर्हसि देवेश मम हर्षविवर्धनं। श्रीभगवानुवाच शृणुदेवी महामन्त्रमापतुद्धारहेतुकं सर्वदुःखप्रशमनं सर्वशत्रुनिबर्हनम् अपस्मारादिरोगाणां ज्वरादीनां विशेषतः नाशनं स्मृतिमात्रेण मन्त्रराजमिमं प्रिये ग्रहराजभयानाञ्च नाशनं सुखवर्धनं स्नेहाद्वक्ष्यामि ते मन्त्रं सर्वसारमिमं प्रिये सर्वकामार्थदं मन्त्रं राज्यभोगप्रदं नृणां प्रणवं पूर्वमुच्चार्य देवी प्रणवमुद्धरेतु बटुकायेति वै पश्चादापतुद्धारणाय च कुरुद्वयं ततः पश्चात् बटुकाय पुनः क्षिपेतु देवी प्रणवमुद्धृत्य मन्त्रराजमिमं प्रिये मन्त्रोद्धारमिमं देवी त्रैलोक्यस्यापि दुर्लभम् अप्रकाश्यमिमं मन्त्रं सर्वशक्तिसमन्वितं स्मरणादेव मन्त्रस्य भूतप्रेतपिशाचकाः विद्रवन्ति भयार्ता वै कालरुद्रादिवप्रजाः पठेद्वा पाठयेद्वापि पूजयेद्वापि पुस्तकं नाग्निचौरभयं वापि ग्रहराजभयं तथा न च मारीभयं तस्य सर्वत्र सुखवान् भवेत् आयुरारोग्यमैश्वर्यं पुत्रपौत्रादिसम्पदः भवन्ति सततं तस्य पुस्तकस्यापि पूजनात्। श्रीपार्वत्युवाच य एष भैरवो नाम आपतुद्धारको मतः त्वया च कथितो देव भैरवः कल्प उत्तमः तस्य नाम सहस्राणि अयुतान्यर्बुदानि च सारमुद्धृत्य तेषां वै नामाष्टशतकं वद। श्रीभगवानुवाच यस्तु संकीर्तयेतेदतु सर्वदुष्टनिबर्हणं सर्वान् कामान्नवाप्नोति साधकः सिद्धमेव च। शृणुदेवि प्रवक्ष्यामि भैरवस्य महात्मनः आपतुद्धारकस्येह नामाष्टशतमुत्तमं सर्वपापहरं पुण्यं सर्वापद्विनिवारकं सर्वकामार्थदं देवी साधकानां सुखावहं देहाङ्गन्यसनं चैव पूर्वं कुर्यातु समाहितः भैरवं मूर्ध्नि विन्यस्य ललाटे भीमदर्शनम् अक्ष्णोर्भूताश्रयं न्यस्य वदने तीक्ष्णदर्शनं क्षेत्रपं कर्णयोर्मध्ये क्षेत्रपालं हृदि न्यसेतु क्षेत्राख्यं नाभिदेशे च कट्यां सर्वाघनासनं त्रिनेत्रमूर्वोर्विन्यस्य जङ्घयो रक्तपानिकं पादयोर्देवदेवेशं सर्वाङ्गे वटुकं न्यसेतु एवं न्यासविधिं कृत्वा तदनन्तरमुत्तमं नामाष्टशतकस्यापि छन्दोऽनुष्टुबुदाहृतं बृहदारण्यको नाम ऋषिश्च परिकीर्तितः देवता कथिता चेह सद्भिर्वटुकभैरवः धर्मार्थकाममोक्षेषु विनियोगः प्रकीर्तितः। अथ
अष्टोत्तरशतनामस्तोत्रम्। ॐ भैरवो भूतनाथश्च भूतात्मा भूतभावनः क्षेत्रदः क्षेत्रपालश्च क्षेत्रज्ञ क्षत्रियो विराट् श्मशानवासी मांसासी खर्परासी मखान्तकृत् रक्तपः प्राणपः सिद्धः सिद्धिदः सिद्धसेवितः करालः कालसमनः कलाकाष्ठातनुः कविः त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गललोचनः शूलपाणिः खड्गपाणिः कंकाली धूम्रलोचनः अभीरुर्भैरवो भीरुर्भूतपो योगिनीपतिः धनदो धनहारी च धनपः प्रतिभाववान् नागहारो नागकेशो व्योमकेशः कपालभृत् कालः कपालमाली च कमनीयः कलानिधिः त्रिलोचनो ज्वलन्नेत्रस्त्रिशिखी च त्रिलोकपात् निवृत्त नयनो डिम्भः शान्तः शान्तजनप्रियः वटुको वटुकेशश्च खट्वाङ्गवरधारकः भूताध्यक्षः पशुपतिर्भिक्षुकः परिचारकः धूर्तो दिगम्बरः सौरिर्हरिणः पाण्डुलोचनः प्रशान्तः शान्तिदः शुद्धः शङ्करप्रियबान्धवः अष्टमूर्तिर्निधीशश्च ज्ञानचक्षुस्तमोमयः अष्टाधारः कलाधारः सर्पयुक्तः शशिशिखः भूधरो भूधराधीशो भूपतिर्भूधरात्मकः कंकालधारी मुण्डी च व्यालयज्ञोपवीतवान् जृम्भनो मोहनस्तम्भी मारणः क्षोभनस्तथा शुद्धनीलाञ्जनप्रख्या देहो मुण्डविभूषितः बलिभुको बलिभूतात्मा कामी कामपराक्रमः सर्वपत्तारको दुर्गो दुष्टभूतनिषेवितः कामी कलानिधिः कान्तः कामिनी वशकृद्वसी सर्वसिद्धिप्रदो वैद्यः प्रभविष्णुः प्रभाववान् फलश्रुतिः अष्टोत्तरशतं नाम भैरवस्य महात्मनः मया ते कथितं देवी रहस्यं सर्वकामिकं य इदं पठति स्तोत्रं नामाष्टशतमुत्तमं न तस्य दुरितं किञ्चन रोगेभ्यो भयं तथा न शत्रुभ्यो भयं किञ्चित् प्राप्नोति मानवः क्वचित् पातकानां भयं नैव पठेत् स्तोत्रमनन्यधीः मारीभये राजभये तथा चौराग्निजे भये औत्पातिके महाघोरे यथा दुःस्वप्नदर्शने बन्धने च तथा घोरे पठेत् स्तोत्रं समाहितः सर्वे प्रशमनं यान्ति भयात् भैरवकीर्तिनात् एकादशसहस्रं तु पुनश्चरणमुच्यते त्रिसन्ध्यं यः पठेद्देवी संवत्सरमतन्द्रितः ससिद्धिं प्राप्नुयातिष्ठां दुर्लभमपि मानुषः षण्मासान् भूमिकामस्तु स जप्त्वा लभते महीं राजा शत्रुविनाशाय जपेन्मासाष्टकं पुनः रात्रौ वारत्रयं चैव नाशयत्येव शात्रवान् जपेन्मासत्रयं रात्रौ राजानं वशमानयेत् धनार्थे च सुतार्थे च दारार्थे यस्तु मानवः पठेत्वारत्रयं यत्वा वारमेकं तथा निशि धनं पुत्रांस्तथा दारान् प्राप्नुयान्नात्र संशयः रोगी रोगात् प्रमुच्येत बद्धो मुच्येत बन्धनात् भीतो भयात् प्रमुच्येत देवि सत्यं न संशयः यान् यान् समीहते कामांस्तांस्तान्नाप्नोति निश्चितम् अप्रकाश्यमिदं गुह्यं न देयं यस्य कस्यचित्
सत्कुलीनाय शान्ताय रुजवे दम्भवर्जिते दद्यातु स्तोत्रमिदं पुण्यं सर्वकामफलप्रदं ध्यानं वक्ष्यामि देवस्य यथा ध्यात्वा पठेन्नरः ॐ शुद्धस्फटिकसङ्काशं सहस्रादित्यवर्चसम् अष्टबाहुं त्रिनयनं चतुर्बाहुं द्विबाहुकं भुजङ्गमेखलं देवमग्निवर्णशिरोरुहं दिगम्बरं कुमारीशं वटुकाख्यं महाबलं खट्वाङ्गमसि पाशं च शूलं चैव तथा पुनः डमरुं च कपालं च वरदं भुजगं तथा नीलजीमूतशङ्काशं नीलाञ्जनचयप्रभं दंष्ट्राकरालवदनं नूपुराङ्गदभूषितम् आत्मवर्णसमोपेता सारमेयसमन्वितं ध्यात्वा जपेतु सुसंहृष्टः सर्वान् कामान्नवाप्नुयात् एतच्छ्रुत्वा ततो देवी नामाष्टशतमुत्तमं भैरवाय प्रहृष्टाभूत् स्वयं चैव महेश्वरी इति विश्वसारोद्धारतन्त्रे आपदुद्धारकल्पे भैरवस्तवराजः समाप्तः। सर्वे जनाः सुखिनो भवन्तु, लोकाः समस्ताः सुखिनो भवन्तु। ओं नमः शिवाय।